हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोः दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतां सोद्भवो भानुरुतिबीजं देवकीनन्दनस्रष्टेति शक्तिः उद्भवः क्षोपणो देव इति परमो मन्त्रः शङ्खबृन्नन्दकीशक्रीतकीलकं सार्ङ्गदन्वागदाधर इत्यस्त्रं रताङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामासामहः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे श्रीसहस्रनामजपे विनियोगः ध्यानम् शुचिमणिविलसत्सैकतैर्मौक्तिकानां मालाक्लुप्तासनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैर्परिविरजितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादलिनलिनगता सङ्गपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदस्वनिलकचन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोध्यौ मुखमपि दगनो आस्तेयमुद्धिः